सर्वेभ्यो नमः। देववाणी संस्कृतं यूट्यूब चलदृश्यं प्रति भवतां भवतीनां च हार्दं स्वागतम्। मित्राणि, अद्य वयं प्रौढरचनानुवाद कौमुदी पुस्तकस्य श्रृंखलायाम् एकविंशतितमीं कक्षां पठिष्यामः। शोभनम्, एकविंशतितमी कक्षा अस्ति। विंशतिः कक्षाः अद्य पर्यन्तं पाठिताः। ताः सर्वाः कक्षाः अत्र यूट्यूब मध्ये क्रमानुसारेण वर्तन्ते। कश्चिदपि जनः, कश्चिदपि पाठकः, काचिदपि पाठिका वा कदापि कुत्रापि एताः सर्वाः कक्षाः पठितुं शक्नोति। गतकक्षायां मया तृतीयस्य अभ्यासस्य यः पठनभागः अस्ति तत् पाठितः। शोभनम्। तदनन्तरं गृहकार्यं प्रदत्तम् अस्ति। गृहकार्ये अत्र अनुवादाः सन्ति। अद्य अस्यां कक्षायां तेषाम् अनुवादानां मेलनं, कार्यस्य परिशीलनं कारयामि। शोभनम्। यत्किमपि लिखितम् अस्ति उद्घाटयतु, परिशीलनं करोतु। यत्र कुत्रापि दोषः अस्ति समीचीनं करोतु। शोभनम्। यदि कस्यचित् पार्श्वे पुस्तकं नास्ति चेत् देववाणी संस्कृतम् ऑनलाइन संस्थानं प्रति संपर्कं कृत्वा पुस्तकं प्राप्तुं कश्चिदपि कोऽपि जनः शक्नोति। शोभनम्। चलन्तु। अस्य पुस्तकस्य लेखकः वर्तते डॉक्टर कपिलदेव द्विवेदी महोदयः। शोभनम्। एतैः अनेकानि पुस्तकानि लिखितानि सन्ति संस्कृतविषयम् अधिकृत्य। शोभनम्। तेषु संस्कृत अनुवादस्य कृते प्रौढपुस्तकम् एतत् पुस्तकम् अस्ति, प्रौढरचनानुवाद कौमुदी। तृतीये अभ्यासे एते अनुवादाः सन्ति। अत्र संस्कृत बनाओ इति लिखितमस्ति क विभागः, तदनन्तरं ख विभागः। क विभागे 4 अनुवादाः सन्ति। ख विभागे 24 अनुवादाः सन्ति। ग विभागे 11 अनुवादाः सन्ति। शोभनम्। अस्तु, परिशीलनं करोतु क्रमशः। अत्र मया लिखितम् अस्ति सर्वम्। प्रथमः अनुवादः वर्तते क विभागः। प्रथमम्, सुशीला सवेरे उठी, उसने माता और पिता को प्रणाम किया, पाठ पढ़ा, लेख लिखा, व्याकरण याद किया, खाना खाया और विद्यालय गई। शोभनम्। मेलनं करोतु।
सुशीला प्रातः काले उदतिष्ठत् सा पितरौ प्राणमत् पाठम् अपठत् लेखम् अलिखत् व्याकरणम् अस्मरत् भोजनम् अखादत् विद्यालयं चागच्छत्। शोभनं सरलम् अस्ति, कठिनं नास्ति। द्वितीयम्, पार्वती उपवन में गई, उसने फल देखे, फूल दे सूंघे, पेड़ पर चढ़ी, लता से फूल चुने और फूलों को घर लाई। अनुवादः पार्वती उपवनम् अगच्छत्, सा फलानि अपश्यत्, पुष्पाणि अजिघ्रत्, वृक्षम् आरोहत्। पुष्पाणि च गृहम् आनयत्। शोभनम् तृतीयम्, न इधर का रहा न उधर का रहा। अनुवादः इतो भ्रष्टस्ततो भ्रष्टः। अस्य एषः अनुवादः भवति, संक्षिप्त अनुवादः। इतो भ्रष्टस्ततो भ्रष्टः, न इधर का रहा न उधर का रहा, न घर का न घाट का, धोबी का कुत्ता घर का न घाट का। चलंतु चतुर्थम, लड़की पराई संपत्ति है। अत्र एषः अनुवादः दत्तः अस्ति, समीचीनं, सिद्धान्तरूपेण उत्तमं नास्ति। कन्या परकीया संपत्तिरस्ति, कन्या परकीया संपत्तिः अस्ति। अग्रे अ इति वर्तते, तस्मात् विसर्गस्य रेफ एव तिष्ठति, विसर्गः न भवति। तो संपत्तिरस्ति पृथक् पृथक् अपि कृत्वा लेखितुं शक्नोति, संपत्तिः अस्ति एवमपि लेखितुं शक्नोति। अथवा अर्थो हि कन्या परकीय एव। अत्र प्रौढ साहित्ये एवं अस्य कृते प्रयोगः दृश्यते। अर्थो हि कन्या परकीय एव। परकीयः अत्र विसर्ग संधि कारणेन विसर्गस्य लोपः कृतः अस्ति। ख विभागः, मेरा शरीर आगे जा रहा है और मन अपरिचित सा होकर पीछे की ओर दौड़ता है। अनुवादः मम शरीरम् अग्रे गच्छति, मनश्च अपरिचितमेव पश्चात् धावति। अत्र कामा अस्ति, अत्र आवश्यकता नास्ति, दोषः अस्ति, अयं लोपं करोतु। मनश्च अपरिचितमेव पश्चात् धावति। द्वितीयम्, बुद्धिमानों का समय काव्य शास्त्र के विनोद में बीतता है। अनुवादः बुद्धिमतां समयः काव्य शास्त्रस्य समालोचने व्ययेति। श्रवणं पश्यतु ध्यानेन, व्ययेति माने व्ययः भवति, एवमपि लिखितुं शक्नोति व्ययः भवति या व्ययी भवति, अथवा अत्र क्रियापदम् अस्ति साक्षात् व्ययेति, अथवा
एवमपि लेखितुं शक्नोति काव्यशास्त्र विनोदेन कालो गच्छति धीमताम्। अत्र श्लोके अपि कस्मिंश्चित् श्लोके अपि एषः भावः वर्तते। तस्य भावस्य कृते तत्र श्लोके एषा पंक्तिः अस्ति, काव्यशास्त्र विनोदेन कालो गच्छति धीमताम्। और आगे इतोपि एका पंक्ति अस्ति मूर्खाणां कृते तृतीयम, निरर्थक बकवाद से विद्वानों में मेरी हंसी हो जाएगी। अनुवादः, अनर्गल प्रलापेन विद्वत्सु मम उपहासो भविष्यति। अनर्गल प्रलापेन, निरर्थक बकवाद से, विद्वत्सु मम उपहासो भविष्यति। अथवा विदुषां मध्ये अनर्गल प्रलापेन उपहास्यतां गमिष्यामि। समानः अर्थः अस्ति। इतोपि भिन्न प्रकारेण अस्य अनुवादः भवितुम् अर्हति, परन्तु तत्र द्रष्टव्यम् अस्ति भावः एवम् अस्ति अथवा नास्ति। शोभनं, शब्दशः मेलनं न, भावशः मेलनम्। विदुषां मध्ये अनर्गल प्रलापेन उपहास्यतां गमिष्यामि। चतुर्थम, न चले तो गरुण भी एक पैर नहीं सरक सकता। अनुवादः, अगच्छन् वैनितेयोऽपि पदमेकं गन्तुं न शक्नोति। अगच्छन् वैनितेयोऽपि पदमेकं गन्तुं न शक्नोति। अगच्छन् अस्ति, अगच्छन् न जाते हुए, ये क्षत्रिय प्रत्यांत शब्द अस्ति। गच्छन् नई समासः अस्ति आगच्छन्। पंचमम, उस बालिका का नाम भारती रखा गया है। अनुवादः, सा बालिका भारत्याख्यां जगाम। भारती न आख्यां न, भारती जगाम प्राप्तवती। षष्ठम, जलाशय तक प्रिय व्यक्ति को पहुंचाने जाना चाहिए। अनुवादः, स्निग्धाः जनाः ओदकान्तम् अनुगन्तव्यः। स्निग्धः प्रियः जनः व्यक्तिः ओदकान्तम, जलाशय तक ओदकान्तम पहुंचाने जाना चाहिए। अनुगंतव्यः, तेन सह गंतव्यः, माने तेन सह अस्माभिः गंतव्यम्। सप्तमम, राजा दिलीप छाया की तरह उस गाय के पीछे चला। अनुवादः, राजा दिलीपः छायेव तां धेनुम् अनुजगाम। लिट् लकारस्य अत्र प्रयोगः वर्तते। अस्य लिट् लकारस्य, छाया इव छायेव। अष्टमम, सुदक्षिणा इस प्रकार गाय के मार्ग पर चली जैसे श्रुति के अर्थ के पीछे स्मृति चलती है। अनुवादः, सुदक्षिणा धेनोः मार्गे इत्थमचलत् यथा श्रुतेरर्थं स्मृतिः। नवमम, मैं आपकी बात नहीं समझा। अनुवादः, अहं भवतः कथनं नैव अवागच्छम्।
लङ् लकारस्य प्रयोगः अस्ति अवागच्छम्। दशमम्, आगे की बात तो समझ में आ गई। अनुवादः, अग्रिमं वृत्तान्तं सम्यक् अवगतमेव। अथवा परस्ताद् वृत्तान्तम् अवगम्यत एव। परस्तात् अग्रिमं वृत्तान्तम् अवगम्यत एव। एकादशम, मैं अपने आप को अपराधी सा समझ रहा हूं। अनुवादः, अहम् आत्मानम् अपराधिनमेव अवगच्छामि। शोभनं, पृथक् पृथक् एवं भविष्यति। अहम् आत्मानम् अपराधिनम् एव अवगच्छामि। अथवा एवमपि भवितुमर्हति कृतापराधमेवात्मानम् अवगच्छामि। कृतापराधम् एव आत्मानम् अवगच्छामि। द्वादशम, मेरी बुद्धि कुछ निश्चय नहीं कर पा रही है। अनुवादः, मम बुद्धि किमपि निश्चेतुं न पारयति। अथवा एवमपि भवितुमर्हति न मे बुद्धिर्निश्चयम् अधिगच्छति। न मे बुद्धिः निश्चयम् अधिगच्छति। एवं पृथक् पृथक् कृत्वा अपि लेखितुं शक्यते। त्रयोदशम, अगस्त्यादि ऋषियों से वेदांत पढ़ने के लिए मैं वाल्मीकि के पास से यहाँ आई हूँ। अनुवादः, अगस्त्यादि महर्षिभ्यः वेदान्तमधिगन्तुमहं वाल्मीकेः सकाशात् अत्र समागतास्मि। ठीक है, अगस्त्यादि महर्षिभ्यः वेदान्तम अधिगन्तुम् अहं वाल्मीकेः सकाशात् अत्र समागतास्मि। तो समागता अस्मि एवमस्ति, समागता अस्मि, समागतास्मि। चतुर्दशम, हम आपकी यह बात स्वीकार करते हैं। अनुवादः, वयं भवतः एतत् कथनं स्वीकुर्मः। अथवा अभ्युपगतं तावदस्माभिरेवम्, अभ्युपगतं तावत् अस्माभिः एवम्, एवमस्ति। पंचदशम, मेरे घर पर पाहुन आए हैं। पाहुन नाम भवति अतिथि। अनुवादः, मम गृहम् अतिथयः समागताः सन्ति। तो अतिथयः अस्य पर्यायवाची शब्दः इतोपि अस्ति प्रागुणिकाः। बहुवचने अस्ति प्रागुणिकाः। प्रागुणिकाः नाम अतिथयः। षोडशम, सज्जन सज्जनों के घर आते हैं। अनुवादः, सज्जनाः सज्जनानां गृहं समागच्छन्ति। सप्तदशम, कमला विद्यालय से घर लौटकर आई। अनुवादः, कमला विद्यालयात् गृहं प्रत्यागच्छत्। अष्टादशम, ऋषि दयानंद घर से निकलकर वन में गए। अनुवादः, ऋषि दयानन्दः गृहात् निर्गत्य वनं जगाम।
एकोनविंशतितमाहं तमम् प्रयाग में गंगा और यमुना मिलती है या मिलती हैं ऐसा भी होगा, ठीक है। अनुवाद, प्रयागे गंगा यमुना च संगच्छेते अथवा मिलतः मिलतः एव एषः शब्दापि लेखितुं लेखितुं शक्यते। संगच्छेति द्विवचनमस्ति, गंगा यमुना। विंशतितमं मिलकर चलो मिलकर बोलो, संगच्छध्वं संवदध्वम्। अग्रे ऋग्वेदस्य संगठनसूक्तस्य मंत्रांशः वर्तते। संगच्छध्वं संवदध्वं संभो मनांसि जानतां यत् देवाभागं यथा पूर्वे संजानानामुपासते। अत्र मिलकर चलो मिलकर बोलो, तो मिलकर चलो संगच्छध्वं, मिलकर बोलो संवदध्वम्। अथवा एकत्रीभूय चलता एकत्रीभूय वदत एवमपि भवितुमर्हति। एकविंशतितमम् चंद्रमा निकलता है अंधकार दूर होता है। अनुवादः चंद्रः आविर्भवति तमः दूरीभवति। अथवा निशानाथः उद्गच्छति तिमिरम् अपगच्छति। निशानाथः उद्गच्छति तमः तिमिरम् अपगच्छति। द्वाविंशतितमम् पक्षी आकाश में उड़कर जाते हैं। अनुवाद खगाः आकाशम उत्पतन्ति अथवा पक्षिणः गगनम उद्गच्छन्ति एवमपि भवितुमर्हति। त्रयोविंशतितमम् शिष्य गुरु के पास गया। अनुवादः शिष्यः गुरुम् उपागच्छत् अथवा एवमपि भवितुमर्हति अन्तेवासी आचार्यं निकषा गच्छते स्म। चतुर्विंशतितमं मेघ रहित चंद्रमा को चांदनी प्राप्त हुई। अनुवादः मेघ रहितश्चंद्रश्चंद्रिकाम् अलभत। मेघ रहितः चंद्रः चंद्रिकाम् अलभत। अत्र संधिकृतः अस्ति। अथवा एवमपि भवितुमर्हति मेघमुक्तमियं कौमुदी चंद्रमुपागता। मेघमुक्तम् मेघ रहित एवं अस्ति न, मेघमुक्तम इयम, मेघ रहित माने मेघमुक्तम इयम कौमुदी चंद्रम एवं तेतु अस्य आवश्यकता नास्ति। अत्र हाँ ठीक है। मेघमुक्तम चंद्रम इयं कौमुदी उपगता एवं अस्ति। मेघ रहित चंद्रमा को इयं कौमुदी उपगता माने इयं कौमुदी प्राप्तवती। ग विभागः प्रथमम् कमला ने होल्डर से कॉपी पर लिखा। अनुवाद कमला कलमेन पुस्तिकायां लेखम अलिखत। पुस्तिकायां अथवा पंजिकायाम् अपि, पंजिकापि पुस्तिका समान शब्दः अस्ति। द्वितीयम् उमा ने डंडे से बंदर को मारा। अनुवाद उमा दंडेन कपिम अताड़यत।
तृतीयम बालक गेंद से खेला। अनुवादः बालकः कन्दुकेन क्रीडितवान्। अथवा लङ्लकारस्य प्रयोगः अपि भवितुमर्हति अक्रीडत्। चतुर्थम धनहीन दुख से जीते हैं। अनुवाद निर्धनाः दुःखेन जीवन्ति अथवा धनहीनाः दुःखेन जीवन्ति तस्मात् धनस्य आवश्यकता अस्ति। पंचमम शांति ने सरलता से पुस्तक पढ़ ली। अनुवाद शांति ही सरलतया पुस्तकम अपठत अथवा पठितवती अथवा तु प्रत्ययस्य अपि प्रयोगः भवितुमर्हति। षष्ठम उसका नाम कृष्ण है। अनुवाद सा नाम्ना कृष्णोऽस्ति अथवा एवमपि भवितुमर्हति तस्य अभिधानं कृष्णो अस्ति अथवा तस्य नाम कृष्णो अस्ति एवमपि भवितुमर्हति। सप्तमम् उसका गोत्र भारद्वाज है। अनुवाद तस्य गोत्रम भारद्वाजोऽस्ति। अथवा स गोत्रेण भारद्वाजः एवमपि भवितुमर्हति। स गोत्रेण भारद्वाजः अर्थात तस्य गोत्रं भारद्वाजः अर्थः समानः। अष्टमम वह सम मार्ग से आता है। अनुवादः स समेन मार्गेण आयाति। नवमम उसने एक वर्ष में गीता पढ़ी। अनुवादः स एकेन वर्षेण गीताम अपठत् अथवा अपठत् इत्यस्य स्थाने पठितवान् एषः अपि भवितुमर्हति। अथवा तेन एकेन वर्षेण गीता पठिता एवमपि भवितुमर्हति। तेन एकेन वर्षेण गीता पठिता अत्र ए कर्मवाच्य अस्ति। दशमम वह 7 दिन में निरोग हुआ। वस्तुतः शुद्ध शब्दः वर्तते निरोगः। निरोगः नास्ति संस्कृत भाषाया शब्दः अस्ति निरोगः। स सप्तभिर्दिनैः आरोग्यमलभत। अथवा स सप्तभिः दिवसैः नीरोगः जातः। ये मात्र नीरोगः जातः। एकादशम अंतिमम वह धर्म से बढ़ता है। अनुवादः स धर्मेण वर्धते। शोभनम एते अनुवादाः आसन्। तृतीयः अभ्यासः पूर्णतः समाप्तः। शोभनम् इतो अग्रे चतुर्थः अभ्यासः। आगामिन्यां कक्षायां पठिष्यामः चतुर्थः अभ्यासः। शोभनम् अस्मिन् पुस्तके एवं षष्ठिः अभ्यासाः सन्ति। षष्टिः अभ्यासाः सन्ति। षष्ठ्यभ्यासानाम् अभ्यासे सति भवतीनां वा संस्कृते प्रावीण्यम् आगमिष्यति। भवन्तः भवत्याः वा
संस्कृत भाषायां नैपुण्यं प्राप्स्यन्ति, परं धैर्यपूर्वकं नैरन्तर्येण पठनस्य अभ्यासः भवेत्। मध्ये मध्ये अवकाशः न भवेत्। श्रवणं चलन्तु। आगामिन्यां कक्षायां चतुर्थम् अभ्यासं पठामः। एवं क्रमः अस्ति। पुनः शब्दकोशः भवति, तत्र शब्दरूपाणि अपि भवन्ति, धातुरूपाणि अपि भवन्ति, धातवः भवन्ति, उपसर्गपूर्वकाः धातवः भवन्ति। एकस्य धातोः अनेके अर्थाः कथं भवन्ति। उपसर्गपूर्वकः एकः एव धातुः अनेकान् अर्थान् लभते। एवं प्रत्येकस्मिन् अभ्यासे भवति। तदनन्तरं नियमाः भवन्ति, नियमान् पठामः। श्रवणं चलन्तु। अत्र प्लेलिस्ट मध्ये एकः विभागः अस्ति, प्रौढरचनानुवादकौमुदी। तस्मिन् विभागे अस्य प्रौढरचनानुवादकौमुदी पुस्तकस्य सर्वाः कक्षाः क्रमेण प्राप्तुं शक्यन्ते। शोभनम्। यदि क्लेशः भवति, कष्टः भवति, बाधा भवति अन्वेषणे, तदा देववाणी संस्कृत ऑनलाइन संस्थानस्य याः वाट्सप् संख्याः वर्तन्ते तत्र संपर्कः कर्तव्यः। शोभनम्। एतत् संस्थानं सर्वं निःशुल्कं कार्यं करोति। शुल्कस्य दानस्य आवश्यकता नास्ति। चलन्तु। सर्वेभ्यो नमः।